भवानी शंकरौ वंदे श्रद्धा भवानी शंकरौ वंदे श्रद्धा विश्वास रूपिणौ याभ्यां विना न पश्यन्ति सिद्धाः स्वान्तस्थमीश्वरम्। तो इदानीं वयं भगवन्तं शिवं मातरं पार्वतीं संस्मृत्य प्रणिपत्य च राजनीति समुच्चयम् इति ग्रन्थस्य पंचदश संख्याकं श्लोकम् अद्य वयं पठिष्यामः। अतीव प्रभावकारी, अतीव व्यवहार शिक्षा प्रदाता अयं श्लोकः विद्यते। आचार्य चाणक्यः पूर्वेषु श्लोकेषु व्यवहार संबद्ध शिक्षाः प्रदत्तवान् अस्ति। अत्रापि तेन अतीव उत्तमा शिक्षा या व्यवहारिकी शिक्षा वर्तते सा विद्या प्रदीयते। पश्यन्तु, अस्माकं समाजे कति तादृशाः जनाः सन्ति येषाम् उपरि अस्माकं विश्वासः न विधेयः। अस्माभिः तेषाम् उपरि विश्वासः न विधेयः। कीदृशाः जनाः सन्ति, कति तादृशाः जनाः सन्ति और ते के सन्ति, एतत् सर्वं वर्णयति अस्मिन् श्लोके आचार्य चाणक्यः। वयं किं कुर्मः? वयं तु प्रायः सामान्यतया एव समेषां जनानाम् उपरि विश्वासं कुर्मः। यदि अज्ञानतापूर्वकम् अस्माभिः विश्वासः क्रियते चेत् तर्हि वयं मूर्खाः। यथा महाभारते अपि निगदितं वर्तते, मूर्खस्य एकं लक्षणं निगदितमस्ति महाभारतेऽपि। किम्? अविश्वास्यः नैव विश्वास्यः। यः अविश्वास्यः विश्वसिति, यः अविश्वस्ते विश्वसिति सः मूर्खः। मूर्खः कः भवति? यः अविश्वस्ते विश्वसिति, अविश्वस्ते विश्वासपात्रं विचिन्त्यैव स्वकीयं गोपनीयं तत्र रहस्यं निगदति, निश्चयेन सः मूर्खः एव। यतोहि गोपनीयं बिन्दुं स्वीकृत्य तज्जनः किं करोति? परान् वदति, परान् निगदति, तत् रहस्यं सर्वत्र विस्तारयति। अतः तव रहस्यं न, किं विवृतं भवति तत्सर्वम्। अतः एतदर्थं भवान् स्वकीयं लक्ष्यं, स्वकीयम् उद्देश्यं स्वजीवने नैव प्राप्स्यति। यतोहि संसारोऽयं बहु विचित्रः वर्तते। यत् गोपनीयमस्ति, यद् गुह्यमस्ति तत् अस्माभिः गोपनीयं। नो चेत् दुष्टाः तस्य लाभं विधास्यन्ति, तस्य लाभं नेष्यन्ति, भवन्तः वञ्चिताः भविष्यन्ति। अतः महाभारतेऽपि मूर्खस्य लक्षणं निगदितं वर्तते। किं निगदितमस्ति? तत्र महर्षि दयानंद सरस्वतिना संकलितम् एकं पुस्तकं वर्तते, व्यवहारभानु। तत्र मूर्खस्य लक्षणम् उक्तं विद्यते। तो कः तादृशः मूर्खः वर्तते? यः अनाहूतः प्रविशति। मूर्खस्य एकं लक्षणं निगदितं तत्र, यः अनाहूतः प्रविशति। पुनश्च मूर्खस्य पुनः किं लक्षणमस्ति? अस्पृष्टो बहुभाषते। अस्पृष्टो बहुभाषते अर्थात कश्चित् वक्तुं न पृष्टवान् परन्तु अपृष्टैव यः भाषते, अधिकं भाषते, नितरां भाषते, विचिन्त्य नैव भाषते, तादृशः जनः अपि मूर्खः भवति। पुनश्च यः अविश्वस्ते विश्वसिति,
सः अपि मूर्खः भवति, निकृष्टः जनः। अतः तत्र महाभारते अपि निगदितम्, तत्र आचार्यचाणक्यः अपि अस्मिन् श्लोके स्पष्टतया वदति, के तादृशाः जनाः सन्ति ये अविश्वास्याः सन्ति, ये अविश्वासपात्राणि सन्ति, तेषां जनानाम् उपरि कथं विश्वासः करणीयः न वा करणीयः इति विषये अस्मिन् श्लोके आचार्यचाणक्यः कथयति। पश्यन्तु, शृण्वन्तु ध्यानेन। नखीनाञ्च नदीनाञ्च शृङ्गीणां शस्त्रपाणिनां विश्वासो नैव कर्तव्यः स्त्रीषु राजकुलेषु च। नखीनाञ्च नदीनाञ्च शृङ्गीणां शस्त्रपाणिनां विश्वासो नैव कर्तव्यः स्त्रीषु राजकुलेषु च। न? तो नखीनाञ्च नदीनाञ्च शृङ्गीणाञ्च शस्त्रपाणिनां विश्वासो नैव कर्तव्यः स्त्रीषु राजकुलेषु च। अत्र पश्यन्तु कानि सन्ति सन्धियुक्तानि पदानि। नखीनां च इति नखीनाञ्च, नदीनाञ्च नदीनां च, पुनश्च विश्वासो नैव, विश्वासः नैव, नैव न एव नैव, एवं सन्ति अत्र सन्धियुक्तानि पदानि। अत्र वयं पश्यामः अस्य श्लोकस्य अन्वयम्। अत्र कर्तृपदं नैव वर्तते, अतः नरेण मनुष्येण वा इति पदस्य आनयनम् अस्माभिः विधेयम्। नरेण मनुष्येण नखीनां नदीनाम्। अत्र वारद्वयं चकारस्य प्रयोगः आगतः वर्तते, अतः एकस्य चकारस्य प्रयोगः सुप्रयुक्तः वर्तते, परन्तु एकस्य चकारस्य प्रयोगः केवलं पादपूर्तिः समागतः। अतः एक एव चकारः अस्माभिः अत्र आनेतव्यः। पश्यन्तु, नरेण नखीनां नदीनां शृङ्गीणां शस्त्रपाणिनां स्त्रीषु राजकुलेषु च विश्वासः न एव कर्तव्यः। अयमन्वयः। एक बार हम पुनः पश्यन्तु, यतोहि अहं तत्र श्यामपट्टस्य प्रयोगं न करोमि, एतदर्थमेव पुनः अहं वदामि। एकं श्लोकं वारद्वयं वारत्रयम् अहम् अत्र कथयामि, एतदर्थमेव। पश्यन्तु पुनः एकवारम् अन्वयं। न नरेण मनुष्येण वा नखीनां नदीनां शृङ्गीणां शस्त्रपाणिनां स्त्रीषु राजकुलेषु च इति चकारस्य पुनः प्रयोगः। वारद्वयं चकारस्य प्रयोगः विहितः आचार्यचाणक्येन, परन्तु एकस्य एव चकारस्य प्रासंगिकता अत्र दृश्यते, यस्य प्रयोगः अन्ते च अस्ति। अतः नरेण नखीनां नदीनां शृङ्गीणां शस्त्रपाणिनां स्त्रीषु राजकुलेषु च विश्वासः न एव कर्तव्यः इति अन्वयः भविष्यति। अत्र पश्यन्तु समस्त पदानां विषये। अत्र पश्यन्तु शस्त्रपाणिनां, शस्त्राणि पाणौ यस्य सः इति शस्त्रपाणिः। यथा चक्रपाणि भवति, चक्रं पाणौ यस्य सः इति चक्रपाणिः, शस्त्रं पाणौ यस्य सः इति शस्त्रपाणिः, तेषां शस्त्रपाणिनां। पुनश्च पश्यन्तु, राजकुलेषु, राज्यः कुलम् इति राजकुलं, तेषु राजकुलेषु। अत्र पदद्वयमेव समस्तपदम्। इदानीं वयं पदानां परिचयं कुर्मः। नखीनां, तो नखः नखं वा अस्ति अस्य इति नखी,
अत्र णिनि प्रत्ययः भवति। नखम अस्ति अस्य इति नखि, तो नखि नखिनौ नखिनः, तत्र नकारान्त पुल्लिंग शब्दः, हलन्त नकारान्त पुल्लिंग शब्दः, षष्ठी विभक्तौ बहुवचने भवति नखीनाम्। नदीनां तत्र अजन्त इकारान्त स्त्रीलिंग शब्दः, अस्मिन् पदे षष्ठी विभक्ति बहुवचनम् अस्ति। शृङ्गीणां शृङ्गम् अस्ति अस्य इति शृङ्गी, अत्रापि णिनि प्रत्ययः। अत्र शृङ्गीणां, शृङ्गी शृङ्गिणौ शृङ्गिणः, अत्र हलन्त नकारान्त पुल्लिंग शब्दः, तस्य षष्ठी विभक्तौ बहुवचने भवति शृङ्गीणां। पुनश्च शस्त्रपाणिनाम्, अत्र अजन्त इकारान्त पुल्लिंग शब्दः, तस्य षष्ठी विभक्तौ बहुवचने भवति शस्त्रपाणिनाम्। विश्वासः अजन्त अकारान्त पुल्लिंग शब्दः, प्रथमा विभक्तौ एकवचने वर्तते। नैव न इति अव्ययम्, एव इति अव्ययम्, कर्तव्यः डुक्रीकरणे धातोः तद्यत् प्रत्ययः अत्र अस्ति, कर्मणि एव अस्ति तत्। स्त्रीषु अजन्त इकारान्त स्त्रीलिंग शब्दः, तस्य सप्तमी विभक्तौ बहुवचने भवति स्त्रीषु। पुनश्च राजकुलेषु, अत्रापि अजन्त अकारान्त नपुंसकलिंग शब्दः, सप्तमी विभक्तौ बहुवचने अस्ति इदं पदं, च इति अव्ययं समुच्चयात्। तो इदानीम् अत्र वाक्यप्रकारः कः? अत्र कर्मणि एव वाक्यः वर्णितः अस्ति, लिखितः अस्ति अत्र। अतः नरेण विश्वासः न एव कर्तव्यः। कुत्र न कर्तव्यः? केषां न कर्तव्यः? नखीनां, नदीनां, शृङ्गीणां, शस्त्रपाणिनां, स्त्रीषु, राजकुलेषु च। अयम् अन्वयः भविष्यति, वाक्यम् एवमेव भविष्यति। अत्र वयं पश्यामः, अत्र समेषां पदानां व्याख्यां नरेण मनुष्येण, नखीनां नखयुक्त जनानां, नखयुक्त प्राणिनां, नखधारिणां प्राणिनां, नदीनां, सरितां, शृङ्गीणां, शृङ्गयुक्त प्राणिनां, शस्त्रपाणिनां, शस्त्रधारिणां जनानां, स्त्रीषु, कलत्रेषु, राजकुलेषु, राजपरिवारेषु च विश्वासः विश्वसितिः न एव कर्तव्यः, न एव विधेयः। न एव कर्तव्यः, न एव विधेयः। सरलार्थः कः? आचार्य चाणक्यः कथयति यत् ये जनाः नखं धारयन्ति, येषां नखम् अतीव वर्धितं वर्तते, ये बृहद् नखाः सन्ति, तादृशाः जनाः तादृशाः जनाः वर्जितव्याः, ते विश्वासयोग्याः न भवन्ति। नदीनां विश्वासः अस्माभिः न विधेयः, यतोहि नद्यः क्वचित् शुष्काः भवन्ति, अकस्मात् वर्षाकाले पुनः पूर्णप्रवाहाः भवन्ति न। ये शृङ्गं धारयन्ति ते अपि अविश्वस्ताः भवन्ति। ये शृङ्गं धारयन्ति ते अपि अविश्वास्याः, ये शस्त्रं धारयन्ति ते अपि अविश्वास्याः, याः स्त्रियः सन्ति ताः अपि अविश्वास्याः। और पुनश्च राजपरिवारे या राजपरिवारे ये जनाः भवन्ति तेऽपि अविश्वास्याः भवन्ति। विशिष्टार्थः कः इदानीं दृश्यताम्। आचार्य चाणक्यः अतीव कुशाग्र बुद्धिः वर्तते, एतदर्थं सः कुटिलमतिः अपि वर्तते।
सः जनस्य विषये सम्यक्तया जानाति। कः जनः उपयोगी, कः जनः अनुपयोगी वर्तते, कः जनः किं कर्तुं प्रभवति, कः जनः किं न कर्तुं प्रभवति, एतयोः द्वयोः विषये सम्यक् रूपेण जानाति। अतः तादृशम् एव व्यवहरति। एतदर्थमेव जनाः चाणक्यं कौटिल्यमिति वदन्ति। अत्र पश्यन्तु, वक्रा बुद्धिः, यदा भवान् स्वबुद्ध्या एव सर्वाणि कार्याणि साधयन्ति, तादृशाः दुष्टाः प्रभाविताः अपि भवन्ति। अतः दुष्टाः एव कथयन्ति अयं कुटिलमतिः, स्वयं कुटिलमतिः भूत्वा अपि दुष्टः वदति अपरं कुटिलमतिः। अतः चाणक्यः अपि कुटिलमतिः इति संज्ञया प्रसिद्धः। सम्यक्। तो अत्र पश्यन्तु, समाजे वयं प्रायः सर्वेषु जनेषु मध्ये वसामः, बहुषु जनेषु मध्ये वयं वसामः, तैः सह व्यवहारं कुर्मः। अतः व्यवहारकाले अस्माकं मनसि एवं स्यात् जागरूकता यत् ये जनाः नखधारिणः भवन्ति, येषां नखधारिणः भवन्ति, या ये प्राणिनः नखधारिणः भवन्ति, यथा पश्यन्तु सिंहादयः, व्याघ्रादयः, येषां नखानि अतीव विस्तृतानि भवन्ति, बृहत्तमानि भवन्ति, तादृक् प्राणिभ्यः अस्माभिः दूरे भाव्यम्। अस्माभिः दूरे भाव्यम्। यतोहि वयं व्याघ्रस्य पार्श्वे गच्छामः तर्हि व्याघ्रः किं करिष्यति? अस्माकं स्वागतं विधास्यति? नो, अस्माकं स्वागतं न, अस्माकं हानिं विधास्यति, अस्माकं निर्गलनं करिष्यति, अस्मान् किं खादिष्यति। अतः ते अविश्वासपात्राः, ते अविश्वासपात्रं सन्ति, तेषु विश्वासः अस्माभिः नैव विधेयः। नदीनां विषये कथयति। नदीनां पश्यन्तु, इदानीम् अहं स्मारयामि एकां घटनां, हिमाचले एव जाता अस्ति घटना। ब्यास नद्यां केचित् बहिस्थात् प्रदेशात् तत्र ब्यास नदी दर्शनार्थं समागताः आसन्। ते हिमाचलस्य वातावरणम् अतीव वानस्पतिकं वर्तते, तत्र गिरयः सन्ति, अतीव वनस्पतयः अपि सन्ति। नद्यास्तटे तु इतोपि शोभा वनस्पतिकारणात् संवर्धते। अतः ते सर्वे किं कृतवन्तः? ब्यास नद्याः प्रवाहे काले तस्मिन् प्रवाहः सम्यक् नासीत्, अल्पं जलमासीत्। ते सर्वे एवं विचिन्त्य यत्र जलं तु नास्ति, तर्हि ते मध्ये गत्वा किं शिलायाम् उपरि स्थित्वा तत्र मोबाइल माध्यमेन चलभाषमाध्यमेन चित्राणि आकृष्टुं प्रारभन्त और पुनश्च आमोदमपि च कर्तुं प्रारभन्त। झटिति किं सञ्जातं? तत्र अकस्मात् कलरवः तैः श्रुतः। सः कलरवः जलानां न आसीत्, अपि तु नदीनाम् आसीत्, नद्याः जलस्य कलरवः आसीत्। तच्छ्रुत्वा ते किं कृतवन्तः? ते झटिति धावितवन्तः, परन्तु जलानां प्रवाहः तादृशः वेगवान् आसीत्, ते धावित्वा ते तटं न प्राप्तवन्तः। ततः पूर्वमेव ते किं जलप्रवाहेण तत्र निमग्नाः सञ्जाताः। अतः पश्यन्तु, जलं न्यूनम् आसीत्, परन्तु आकस्मात् जलम् आगतं, जलप्रवाहे ते सर्वे निमग्नाः। अतः ते नदीनाम् उपरि विश्वासः कृतः, तैः परिणामः जलमग्नाः ते सञ्जाताः। अतः एतादृशी घटना अपि मया इदानीं स्मर्यते, यत् नदीनां विश्वासः नैव विधेयः।
एवं विश्वासं कृत्वा इयं नदी अस्ति शुष्का अस्ति तर्हि वयं नद्याः मध्ये गत्वा तत्र विहरामः, तत्र अटामः, अकस्मादपि जलम् आगन्तुं शक्नोति। अतः किं करिष्यति भवन्तः? अतः एवं नदीनाम् उपरि विश्वासः न विधेयः। सङ्गीणां पश्यन्तु, ये अस्माकं परितः या अस्मान् परितः ये सन्ति शृङ्गधारिणः, यथा वृषभः भवन्ति, यदा महिषाः भवन्ति, तादृशाः एव प्राणिनः अविश्वास्याः सन्ति। यथा मेषाः भवन्ति, पुनश्च अन्ये प्राणिनः येषां पार्श्वे शृङ्गाणि भवन्ति, तादृशाः प्राणिनः न विश्वासयोग्याः सन्ति। यतोहि ते कदा तत्र प्रतिघातं करिष्यन्ति, कदा तेषां मनः परिवर्तितं भविष्यति, कदा ते प्रहारं करिष्यन्ति, वयं नैव जानीमः। अतः यदि वयं तेषां पार्श्वे भवामः तर्हि अस्माभिः सावधानैर्भाव्यम् एवम् आशयः वर्तते। सम्यक्? शस्त्रपाणिनां पश्यन्तु, येषां हस्तयोः शस्त्रं भवति, तेषामपि विश्वासः न विधेयः। कदाचित् वार्तालापे एव तादृशी वार्ता निर्गच्छति या क्रोधं स्फोरयति, क्रोधं ज्वलयति। अतः ते किं करिष्यन्ति? शस्त्रम् अस्ति हस्ते, अतः शस्त्रम् एव उद्घाट्य कदाचित् प्रहारमपि कर्तुं शक्नुवन्ति। अतः शस्त्रधारिषु जनेषु अस्माभिः विश्वासः न करणीयः। यदा येषां पार्श्वे शस्त्रं स्यात् तदा तादृशैः जनैः सम्यक् व्यवहारः विधेयः, सम्यक् आचरणं विधेयं, सम्यक् वार्तालापः विधेयः, न एवम्। और पुनश्च स्त्रीषु विश्वासः न विधेयः। एवम् आचार्य चाणक्येन निगदितं। यतोहि स्त्रीणां महत्त्वम् अस्माकं जीवने अधिकं वर्तते, नितरां वर्तते। अत्र आशयः एवं नास्ति स्त्रीणाम् उपेक्षा नैव कर्तव्या। स्त्रीणाम् उपेक्षां न करोति आचार्य चाणक्यः, अपि तु शास्त्रानुकूलमेव वदति कि स्त्रियः अविश्वास्याः भवन्ति। शास्त्रेषु स्त्रीषु चञ्चलता वर्तते, चञ्चलता अधिका अस्ति, रजोगुणप्रधाना भवति स्त्री। अतः स्वभावे चञ्चलता यदा भवति तदा सा स्त्री स्वात्मानं नियन्त्रयितुं न क्षमा भवति। अतः सः क्वचित् अपि दोषे आवन्ना भवितुं शक्नोति। एतदर्थं स्त्रीषु नैव विश्वासः विधेयः। राजकुलेषु इत्यस्य पारिवारिकजनेषु पश्यन्तु, राज्ञः ये पारिवारिकजनाः सन्ति तेषु यदि अस्माभिः किं क्रियते, यदि अस्माभिः वार्ता क्रियते, यदि कदाचित् दोषकारणात् तादृशी वार्ता भवतां मुखात् निसृता, ते सर्वे श्रुत्वैव राजानं सूचिष्यन्ति, राजानं कथयिष्यन्ति, भो अयं जनः तु एवं कथयति स्म आसीत्। अतः राजा किं सूचनां प्राप्य दण्डविधानं करिष्यति, भवन्तं दण्डयिष्यति। एतदर्थमेव राजकुलेषु पारिवारिकजनेषु विश्वासः न करणीयः। ते कदापि मित्राणि न भवितुमर्हन्ति। यदि मित्रं ज्ञात्वा एव भवान् तैः सह मैत्रीं साधयन्ति, निश्चयेन तद् दोषपूर्णं वर्तते। अतः तेभ्यः अपि सावधानेन भाव्यम् एवम् आशयः वर्तते। पश्यन्तु, तथा नीतिशास्त्रे अपि निगदितमस्ति, यथा राजा, राज्ञः मन्त्री, राज्ञः मित्राणि, राज्ञः पारिवारिकजनाः ये सन्ति, वस्तुतः तैः सह व्यवहारः अतीव विचिन्त्य करणीयः। यतोहि यदि भवतां व्यवहारः सम्यक् नास्ति तैः सह, तो निश्चयेन भवतां जीवने सङ्कटम् आगन्तुं शक्नोति। सः राजानं सूचयिष्यन्ति, राजानः किं करिष्यन्ति, राजानः अविचिन्त्येव, यत् सत्यमपि नास्ति तदपि अविचिन्त्येव दण्डविधानं विधास्यन्ति राजानः। अतः राजकुलेषु अविश्वासः न करणीयः।
अर्थात एतस्य श्लोकस्य सारांशः वर्तते यत् एतेषु जनेषु एतेभ्यः जनेभ्यः अस्माभिः सावधानैर्भाव्यम् एवम् आशयः वर्तते। यतोहि कृषकः यदि किं करिष्यति, कृषकः यदि पश्यतु कर्षति क्षेत्रं, तो तस्य तेन सह तु वृषभाः भवन्ति, वृषभौ भवतः, तो किं यदि सः विश्वासं न विधास्यति चेत् तर्हि सः किं करिष्यति? तो विश्वासं तु कर्तुं जनाः कर्तुं शक्यते, विश्वासं कर्तुं शक्यते अस्माभिः, परन्तु तादृशं विश्वासम् अस्माभिः न कर्तुं शक्यते। अर्थात् अस्माभिः सावधानैर्भाव्यम् एवम् आशयः वर्तते। तो तर्हि वयं दृष्टवन्तः यत् कीदृशाः जनाः विश्वासयोग्याः, कीदृशाः जनाः विश्वासयोग्याः न सन्ति न। एवम् अस्माभिः अस्मिन् श्लोके सारांशं दृष्टवन्तः, भावं दृष्टवन्तः, पदानां परिचयं दृष्टवन्तः, सन्धिपदं दृष्टवन्तः, समासपदं दृष्टवन्तः, सर्वम् एवं दृष्टवन्तः और पूर्ण महत्वपूर्णया वाक्ये तदत्र वयं दृष्टवन्तः। तर्हि इदानीं वयं पश्यामः हिन्दीभाषायाम् अस्य श्लोकस्य अर्थं। देखिए आचार्य चाणक्य बहुत सुंदर सी बात कह रहे हैं। वो कह रहे हैं कि देखो हम जहाँ रहते हैं हमारे पास आसपास ऐसे प्राणी भी रहते हैं जिनसे हमें खतरा हो सकता है। हम सामान्य रूप से सभी पर विश्वास नहीं कर सकते। हमारे विश्वसनीय लोग कुछ ही लोग होते हैं। हम सभी विश्वास करने लगे तो हमारा जो जीवन है, जीवन यात्रा, वो संकट में पड़ सकती। इसलिए ये ध्यान करके और समझ करके हमें किन लोगों पर विश्वास करना चाहिए, इस बात पर आचार्य चाणक्य बहुत ही अच्छी तरह से इस श्लोक में कहने का प्रयास कर रहे हैं। वो कहते हैं कि देखिए हमें नख वाले प्राणियों के साथ, जिनके नख बड़े बड़े, जो नख से वार कर सकते, नख से चोट पहुंचा सकते, नख से जो अपनी संरक्षण के लिए प्रयत्नशील होते हैं, ऐसे प्राणियों पर हमें विश्वास नहीं करना चाहिए, नहीं करना चाहिए, न ही करना चाहिए। नहीं कहा यहाँ पर, अर्थात विकल्प नहीं कहा, निश्चय का निश्चयार्थक रूप में कह रहे हैं कि इन पर विश्वास करना ही नहीं चाहिए। तो नखी कैसे प्राणी है? जैसे सिंह है, व्याघ्र है ना, भल्लूक है, आदि जो प्राणी हैं, उन प्राणियों पर विश्वास हमें नहीं करना चाहिए। तो और कौन से प्राणी हैं, और कौन प्राणी हैं जिन पर हमें विश्वास नहीं करना चाहिए? क्योंकि जैसे अगर हम सिंह पर विश्वास करते हैं, भालू पर विश्वास करते हैं, या फिर और जो नखी लोग हैं जिन पर हम विश्वास करते हैं, तो ऐसे लोगों पर विश्वास करने पर क्या होता है, वो कभी भी हमें चोट पहुंचा सकते हैं। अपनी हिंसा के लिए जाने जाने वाले ऐसे लोग आपको कभी भी अपना निवाला बना सकते हैं। तो कभी अगर हम इन लोगों पर विश्वास करते हैं तो हमारी लोक यात्रा संकट में पड़ सकती है। इसलिए आचार्य चाणक्य कहते हैं कि इनसे आप सावधान रहें, इन पर विश्वास मत करें, इनसे सावधान रहें, जागरूकता बनाए रखें। दूसरी बात नदियों के विषय में कहा। देखिए आप, नदी जो होती है उसका प्रवाह कभी भी बढ़ जाता है और कभी भी छोटा हो जाता है। तो आप वर्षा में देखते हैं कि नदियों का प्रवाह बना रहता है, दूसरे ऋतुओं में नदियों का प्रवाह कम रहता है। तो आप ये समझ लीजिए कि किसी भी नदी पर विश्वास हम नहीं कर सकते, क्योंकि नदियों का प्रवाह समयानुसार बढ़ता और घटता रहता है। और अब वर्तमान समय में बहुत ऐसी नदियां हैं जिनको हम क्या किस रूप में जानते हैं, जिनमें बांध दिए गए, जलबंध बांध दिया गया। तो कभी भी समयानुसार, बहुत परिस्थिति अनुसार लोग क्या करते हैं, बांधों को खोल देते हैं और बांधों के कारण नदियों में जल प्रवाह अधिक आ जाता है। अचानक भी कभी आ जाता है और कभी नहीं भी आता है। तो हम
उन नदियों पर, बड़ी नदियों पर विश्वास न करें जो बहुत ही बड़ी नदियां हैं, बहुत ही विस्तृत नदियां हैं। कभी कभी छोटी नदियां भी थोड़े थोड़े जलों के कारण बड़ी विशाल हो जाती हैं, लेकिन थोड़ी देर के लिए रहती हैं। यहाँ पर नदी विशेष से इसलिए बात कहा है क्योंकि नदियों का प्रवाह कभी किसी माध्यम से, कहीं वर्षा होने पर, कहीं जलबंध टूट जाने पर, और कहीं महती वृष्टि के कारण भी जल प्रवाह बढ़ जाता है। इस कारण से हम नदी के अंदर हैं, पता लगा कि जल सूखा हुआ है, थोड़ा सा जल है, वहां पर विचरण कर रहे हैं, वहां पर आमोद विमोद कर रहे हैं, कभी नदी का प्रवाह अचानक बढ़ जाता है तो वहां से निकलने मुश्किल हो जाती है और परिणामतः हम अपनी मृत्यु को भी प्राप्त हो जाते हैं। तो इस तरह नदी पर भी अचानक विश्वास न करें, अर्थात आशय ये है कि नदी में भी आश्वस्त होकर के उसके प्रवाह में विचरण न करें, आसपास अंदर विचरण न करें, क्योंकि अंदर विचरण करने पर क्या हो जाता है, अल्प जल होने पर भी अचानक यदि नदी बढ़ जाए तो फिर आपका जीवन संकट में पड़ सकता है। इसलिए ये जागरूकता रखनी चाहिए। जो सींग वाले प्राणी हैं, जैसे भैंसे, जैसे बैल, और इसके अलावा जैसे मेष, बकरी, कुछ जंतु ऐसे हैं जो निष्पाप हैं, लेकिन फिलहाल उनके जीवन में क्या रहता है, वो कभी भी आपको चोट है, किसी अचानक किसी बिंदु को देख कर उन्हें क्रोध आ जाए और अचानक आप पे वार कर दे, या किसी दूसरे से गुस्साए हुए हों और आस पास आप उसके फटक जाएं तो आपको सींग से आपको चोट पहुंचा सकता है, और चोट क्या नहीं, आपके जीवन का अंतिम अवस्था पर भी पहुंचा सकता है। इसलिए जो सींग वाले प्राणी हैं उन पर भी विश्वास न करें। और जिन व्यक्तियों के हाथ में शस्त्र है, जैसे बंदूक, गन है, पिस्टल है, या फिर तलवार है, या फिर भाला है, आदि जो भी शस्त्र हैं, जिन शस्त्रों के माध्यम से किसी को मार सकता है, किसी को दंड दे सकता है, तो ऐसे व्यक्तियों पर विश्वास न करें। क्योंकि यदि अविवेकी पास है और आपके मुख से कोई ऐसी बात निकल गई जो कि उसके हित के लिए है, तो कभी कभी वो गुस्से और आवेग के कारण उन शस्त्रों का उपयोग कर देते हैं। ऐसा बहुत जगह हुआ है और बहुत सारे दृष्टांत इस विषय में प्राप्त होते हैं। तो शस्त्र युक्त वाले प्राणियों का विश्वास न करें, उनसे जागरूक रहें, उनसे जो है ज्यादा समुचित ही व्यवहार करें। यहाँ से स्त्रियों के विषय में देखो, स्त्रियां आदरणीय है, स्त्री माता है, स्त्री पृथ्वी है, तो धैर्य धैर्य युक्त है, तो स्त्रियां सम्माननीय हैं। लेकिन शास्त्रों में स्त्रियों के विषय में चंचलता का जो प्रभाव है बहुत देखा गया है, शास्त्रों ने इस विषय में बताया है। तो इन पर विश्वास आचार्य चाणक्य कहते हैं कि पूर्ण रूप से नहीं करना चाहिए। विश्वास करें लेकिन पूर्ण रूप से न करें, इन पर भी नजर बनाए रखें, ये आशय। राजकुल का आशय बताया कि पारिवारिक जो राजा के लोग हैं, पारिवारिक लोग हैं, उन पर भी आप यदि मैत्री करते हैं, आपसे कोई त्रुटि हो गई, बात हो गई, तो वो बात क्या हो जाएगी, समायोजित नहीं होगी, वो लोग जा करके राजा तक सूचित कर देंगे, तो राजा आपको दंड विधान कर सकता है। तो इसलिए राज परिवार से मैत्री मत करें, सम व्यवहार रखें, ये आशय है यहाँ पर। और उनसे सावधान ही रहें, उनसे विषय में उनसे व्यवहार भी करें तो अच्छी तरह से करें, उनके साथ उठे बैठे भी तो अच्छी तरह से कहें, क्योंकि अगर आप गलत उठट बैठते हैं या कोई आचरण ऐसा करते हैं तो वो सूचना डायरेक्ट राजा के पास जाती है और राजा आपके जीवन में कोई संकट ला सकता है। इसलिए इनका विश्वास नहीं करना चाहिए, अर्थात इनसे जागरूक रहना चाहिए, इनसे सावधान रहना चाहिए, ये आशय है। तो बहुत ही सुंदर श्लोक बताया, इस श्लोक में बहुत ही सुंदर बात बताई है। तो आज के लिए बस इतना ही, कल फिर हम एक सुंदर श्लोक के साथ आपके समक्ष उपस्थित होंगे। तब तक के लिए ओम शांति शांति शांति।